वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। पार्वती परमेश्वरौ। राजा दिलीपः महर्षेः वसिष्ठस्य आश्रमे अधुना प्राप्तवान् अस्ति। पूजा इत्यादिकं संप्राप्य साक्षात् वसिष्ठदर्शनं करोति। यदा वसिष्ठस्य पुरतः आयाति प्रथमतः गुरोः पादौ पतति, तस्य दर्शनं च करोति। तद् अनन्तरं वसिष्ठः तं राज्यविषयकं प्रश्नं पृच्छति, राज्ये सर्वं कुशलं न वा। तत्र तस्य उत्तरं दातुम् अधुना राजा दिलीपः प्रभवति। सः वदति, कस्मात् मम राज्ये कुशलता न भवेत्? भवान् साक्षात् मानुषीणां दैवीनाम् आपदां प्रतिहर्ता असि, अथवा भवान् प्रतिहर्ता अस्ति इति कृत्वा मम सप्तेषु अपि अङ्गेषु तत्र शिवता वर्तते, कल्याणता वर्तते, सर्वं साधु वर्तते। भवत्येव कारणात् तद्वर्तते। तत्र दैवी आपतीनाम् उदाहरणं दातुं सः वदति, अत्र भवत् मन्त्रशक्तिभिः सर्वेपि मम अरयः, सर्वेपि मम शत्रवः प्रशमिताः भवन्ति। साक्षात् मह्यं कृते किमपि कार्यं न अवशिष्यते। अहं यत् किमपि करोमि तत्तु निरर्थकमेव, यतोहि मन्त्रशक्त्या तत्पूर्वमेव भवता एव साधितं, मया किमपि न कृतं। भवदेव कारणात् दैवी आपद् निवार्यते मन्त्रशक्तैः। ततः उच्यते इतोपि तत्तु दैवी आपत्याः अपरम् उदाहरणम् अस्ति। भवान् विधिवत् यज्ञ यागादिकं जपानुष्ठानम् इत्यादिकं सर्वं करोति इति कृत्वा अत्र वृष्टिः अथवा वृष्टेः अभावः नास्ति। वृष्टेः अभावात् किं भवति? सस्यानाम् अवशोषणं भवति। अवग्रह नाम विरामः। वृष्टेः यथा अवग्रहः भवति, विरामः भवति, तदा सर्वेपि शुष्काः भवन्ति वृष्टेः अभावात्। किन्तु सा वृष्टि एव नित्यं भवति इति कृत्वा मम राज्ये सर्वं कुशलम् अस्ति, मम राज्यं कुशलम् अस्ति। तत्र वृष्टिः अनावृष्टिः इत्यादिकं किमपि नास्ति इति राजा दिलीपः उक्तवान् इति अस्माभिः दृष्टं। So he's telling, I'm trying to say it in English, because of your all your rites and the yajnas you do, the rains come, and something about avagraha with the sasya. Avagraha means वृष्टेः अभावः, विरामः। यदा वृष्टिः न भवति सः कालः अवग्रहः। Avagraha means what? दर्शयामि अहं पुनः। अत्र उच्यते खलु, सस्यानाम् अवग्रह विशोषिणाम् इत्यस्य अर्थः द्रष्टव्यः वर्तते। वस्तुतः रेकॉर्डिंग अपि नास्ति, यस्तनस्त दृश्यते खलु इदं। हे होतः, ओ प्रीस्ट, ओ सैक्रिफाइजर, त्वया विधिवत् अग्निषु आवर्जितं हविः, त्वया भवता विधिवत् विधिपूर्वकं कुत्र अग्निषु अनलेषु आवर्जितं प्रक्षिप्तं हविः। हविः नाम आहुतिः। हविः किं करोति? तेन हविना वृष्टिः भवति। कस्य कृते भवति? सस्यानां कृते वृष्टिः भवति। कीदृशानां सस्यानां कृते? उच्यते अवग्रह विशोषिणाम। अवग्रह मतलब दुष्काल, जहाँ बारिश नहीं होती है ना। तो अवग्रह विशोषिणाम, अवग्रह के कारण जिनका शोषण हो रहा है और होता है,
ऐसे सस्यों के लिए, धान्यों के लिए या जो भी वनस्पतियां हैं उनके लिए वृष्टि ही भवति। नाम किम, भवान विधिवत यज्ञादिकं करोति, हविः यज्ञ आदि करोति, तेन कारणात् वृष्टिः भवति। वृष्टि कस्मै भवति अथवा कस्य कृते भवति? सस्यानां कृते, एतेषां कृते भवति। केषां कृते? सस्यानां कृते, धनधान्यादिकानां कृते। कीदृशाणां धनधान्यादिकानाम् अथवा सस्यानां कृते? ये विरामकाले, वृष्टेः विरामकाले अथवा दुष्काले तेषां शोषणं भवति, तादृशाणां सस्यानां कृते वृष्टिः भवति। भवत्कारणात् एव, भवान् एव हेतुः वृष्टेः इति अर्थः। You are the reason that vrishti happens. Shoshanam is always like, I thought it was some kind of a research. I mean, that's what that word meant. That is shodhanam. Oh yeah, shodhanam. And shoshanam is this one. Shushkatam. Shushka. So there was a drought. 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 Okay. So, hey hotah, O priest, O sacrificer, tvaya, by you, vidivat agnishu, vidipurvaka, yatha vidhi, agnishu, in fire, avarjitam prakshiptam, put, whatever havi is put, ajjadikam, havihi nama ajjadikam, whatever is put in that fire, through that vrishtihi bhavati. Avagraha nama वर्ष प्रतिबंधः, वर्षायाः प्रतिबंधः, वर्षा यदा न भवति सः कालः अथवा तस्य कृते शब्दः उपयुज्यते अवग्रहः। अवग्रहस्य अपरः अपि अर्थः तादृशं चिह्नं दीयते खलु, तत्तु अत्र न। अस्तु, वर्षायाः प्रतिबंधः, यत्र वर्षा न भवति, वृष्टिर्वर्षे तद् अस्माभिः दृष्टं, तेन विशोषणां, वर्षायाः अभावात् किं भवति? शोषणं भवति, शुष्यतां प्राप्नुवन्ति सस्यानि खलु इति कृत्वा तेषां सस्यानां कृते, अवग्रह विशोषिणां सस्यानां कृते वृष्टिः भवति इति अर्थः। सरलं वर्तते। अत्र मनुस्मृतौ अपि एतादृशः, गीतायामपि एतादृशः श्लोकः लभते। अग्नौ, अग्निमध्ये दत्त आहुतिः, दत्त हविः सम्यक् आदित्यम् उपतिष्ठते, आदित्यं गच्छति, प्राप्नोति। आदित्यात् जायते वृष्टिः, आदित्यात् वृष्टिः जायते। अत्र जायते इति शब्दः प्रयुक्तः। सूत्रं स्मरणीयं, हिमालयात् गंगा इत्यादिकं सर्वम् अस्माभिः दृष्टमासीत्। सूत्रं किं? तस् जनि प्रादुर्भावे इति धातोः निष्पादितम्। आदित्यात् जायते वृष्टिः, वृष्टिः किं भवति? अन्नं भवति, अन्नात् किं भवति? प्रजा भवति। अस्तु, ह्यस्तनकक्षायाम् एतत् सर्वम् अधीतम्। अधुना इतोपि किं वदति? एतत् सर्वं यदि साधु अस्ति चेत् दिलीपः किमर्थम् आगतवान्? तदपि श्रावणीयं खलु। तस्य कृते अधुना सः स्टेज सेट करोति। इतोपि किं किम् अस्ति वदति? भवत्कारणात् सर्वं समृद्धमेव। मदीया प्रजा साधु वर्तते, साध्वी वर्तते, तत्र किमपि न्यूनता नास्ति। किम् उच्यते? पुरुषायुषजीविन्यः निरातङ्का निरीतयः यन्मदीयाः प्रजास्तस्य हेतुस्त्वद् ब्रह्मवर्चसम्। समीचीनः साधुः। पुनः वसिष्ठस्य प्रशंसा एव। भवत्कारणात् एव सर्वाः प्रजाः अधुना निरातङ्काः, निरीतयाः, पुरुषायुषजीविन्यः वर्तते इति अर्थः। मदीया, मम, what belongs to me is called मदीयः, right? मदीयाः स्त्रीलिङ्गः इति प्रयुक्तः। कस्मात्? प्रजा इति शब्दः स्त्रीलिङ्गमध्ये वर्तते। मदीयाः प्रजाः, मदीयाः जनाः। कीदृशाः जनाः? प्रथमं वर्तते पुरुष आयुर्जीविन्यः। येषाम् आयुः शतवर्षं यावत् अस्ति, शतवर्षाण्यावत् अस्ति, ताः प्रजाः, मीन्स व्हाट? दे विल लिव
एटलीस्ट हंड्रेड्स ऑफ ईयर शतं वै मनुष्यः इति किमपि पुरुषः पुरुषायुर् शतं वै पुरुषायुर् इति उच्यते खलु। मम प्रजा अपि तावत् जीविन्यः अस्ति इति अर्थः। इतोपि किं विशेषणं प्रजायाः उच्यते निरातङ्काः। आतङ्कवाद इति शब्दः प्रसिद्धः खलु। मम प्रजाः आतङ्कवादात् मुक्ता अस्ति। मम प्रजाः निरातङ्काः। निरीतयः calamities. My praja is free from, my subject is free from public calamity. ततः इतोपि free from fears. निरीतयः fears. ईतयः it means fears. So my subject are free from fears. Also, what is the hetu, what is the cause of that? Yattasya tvad brahmavarchasam hetuhu. Because you are brahmavarchas, bhavatah tejah tatra karanam asti, hetuhu asti. Bhavat eva karanat, because of your spiritual power, all are safe. That is the meaning. So let's see what Mallinatha says about this. अधुना पुरुषस्य आयुः कियत् भवति अत्र प्रदीयते, सर्वं प्रदीयते। आयुः जीवितकालः। व्हाट डज आयु मीन? आयुः मीन्स जीवितकालः। जीवितकालः यावान् कालः वयं जीवामः तावन् अस्माकम् आयुः भवति इति। जितने काल तक हम जीवित रहते हैं उसको आयु बोलते हैं। ठीक है। पुरुषस्य आयुः इति पुरुषायुषम। कियत् भवति सा आयुः? वर्षशतम् इत्यर्थः। वर्षशतम् इति किमर्थम्? उच्यते शतायुर्वै पुरुषः। पुरुषस्य आयुः कियत् भवति, कियान् कालः भवति? उच्यते शतायुः, शतं वर्षाणि, वर्षशतं भवति इत्यर्थः। इति श्रुतेः, श्रुतिप्रमाणं तत्र अस्ति। मदीयाः प्रजाः पुरुषायुषं जीवन्ति नाम किं? शतवर्षपर्यन्तं जीवति नाम तत्र विदाउट एनी रीजन दे डोंट डाई, दे लिव अ लॉन्ग लाइफ। दैट इज द मीनिंग। पुरुषायुष जीविन्यः सन्ति मम प्रजाः। द्वितीयं निरातङ्काः। आतङ्क इत्यस्य भयः इति अर्थः अत्र कृतः। अस्तु, उभयत्र कर्तुं शक्यं। निरातङ्काः नाम निर्भयाः सन्ति। मम प्रजाः निर्भयाः सन्ति इति अर्थः। सर्वत्र स्त्रीलिंग बहुवचनं क्रियते, प्रथमा बहुवचनं, यतो हि प्रजाः इत्यस्य विशेषणं वर्तते। आतङ्कः नाम किं? भयं, आशंका इति हलायुधतः अत्र अर्थः प्रदीयते। तो मम प्रजाः भयरहिताः, आशंकरहिताः, और वी कैन से मम प्रजाः निरातङ्काः, निर्भयाः, निश्शङ्काः इति। अस्तु, निरीतयः, निर्गताः ईतयः एभ्यः ते निरीतयः नाम किम्? ईतयः अतिवृष्टि आदि। आदि शब्देन किं किं स्वीक्रियते? अग्रे अन्ते सः श्लोकः स्थापयिष्यति। ईतयः अस्य अर्थः स्पष्टताम् अत्र आयाति। अत्र तु वाक्यं पूर्णं कुर्मः, ततः तस्य अतिवृष्टि इत्यादिकम् अपि पश्यामः। निरतयः यत् तस्य सर्वस्य त्वत् ब्रह्मवर्चसं। त्वत् नाम तव, ब्रह्मवर्चसं नाम किं? व्रत अध्ययन संपत्तिः एव हेतुः। वर्चसं नाम किं? तेजः। whatever you do, whatever study you do, whatever vrata you do, whatever adhyapana you do, that is the cause of the safeness of my praja. तो आप ही मेरे प्रजा के दिव्य आयुष के लिए, दीर्घ आयुष के लिए
निर्भयता के लिए और निरीता के लिए कारण हो, ऐसा संक्षेप में दिलीप राजा ने अपने वशिष्ठ गुरु जी की प्रशंसा की। अभी उनका कुछ ब्रह्मणः वर्चः ब्रह्मवर्चः। हलायुधः इति हलायुधः मीन्स कोशः वर्तते, यथा अमरकोशः तथा हलायुधेन लिखितः कोशः कोशविशेषः। अस्तु, ब्रह्महस्तिभ्यां वर्चसः। ओके, अत्र कथं तद्रूपं साध्यते, वर्चसम् इति कथं भवति इत्यादि कृते व्याकरणस्य अंशः वर्तते। अच् प्रत्ययः तत्र ब्रह्मशब्दात् भवति इति अर्थः। तत्र ईतयः इति किम् इति प्रश्नः भवति। अतिवृष्टिः, अनावृष्टिः, मूषिकाः, शलभाः, शुकाः, अत्यासन्नाश्च राजानः, षडेता ईतयः स्मृताः। अतिवृष्टि, you have to give me English word for that. Ativrushti means a lot of rain, raining a lot. Anavrushti, like a heavy rain, flood. Heavy rain. Ativrushti, lack of rain. Anavrushti. Mushikaha, rats. Whenever we dhanadhanyadikam used to be there, right? So if there are rats, they cut off that all crops, etc. So mushikaha is also iti sankatam eva. Shalabhaha, tatra शलभाः इति वस्तुतः टिट्टिभिः इति अपि शलभः एव। तत्र आपने वो मक्का का क्रॉन वगैरह देखे हैं ना, तो उसके ऊपर कुछ शलभ नाम कुछ कीटक आकर के बैठता है, उसके पत्ते ही खा जाता है। अभी आपने देखा, खेत में देखा ही होगा, पता नहीं उसको इंग्लिश में क्या बोल देंगे, मुझे यहाँ कुछ दिया है क्या, वैसे नहीं। शलभाः infested with something. So जो क्रॉप्स को खा जाते हैं उनको शलभ बोलते हैं, कुछ कीटक विशेषः। शुकाः तु प्रसिद्धमेव। अतिवृष्टि, अनावृष्टि, मूषिकाः, शलभाः, शुकाः पैरेट्स। ततः प्रत्यासन्न राजानः, प्रत्यासन्न नाम ये बहिस्थाः राजानः सन्ति, ते आक्रमणं कुर्वन्ति, आक्रमणाय ते आगच्छन्ति इति कृत्वा एते षट् एताः ईतयः इत्यर्थः। कुतः इति स्वीकृतम् अयं श्लोकः, कामन्दकनीति इत्यस्मात् स्वीकृतः, कामन्देन लिखिताः नीतयः, तस्मात् सः ग्रन्थः वर्तते कामन्दकः, तस्मात् स्वीकृतः अयं श्लोकः वर्तते। ईतयः स्पष्टम्। अधुना अग्रे सरामः। यदि एतत् सर्वम् अस्ति, इतोपि किं त्वयैवं चिन्त्यमानस्य गुरुणा ब्रह्मयोनिना सानुबन्धा कथं न स्युः सम्पदो मे निरापदः। सम्यक् सरलः श्लोकः अयमपि उच्यते। ब्रह्मयोनिना, ब्रह्मयोनि ब्रह्मा यस्य योनिः नाम किं, ब्रह्मणः जन्मः जातः कस्य, कुलगुरो वशिष्ठस्य। कुलगुरु वशिष्ठः ब्रह्मणः मानसपुत्रः उच्यते इति कृत्वा ब्रह्म एव यस्य साक्षात् जन्मस्थानं, ब्रह्मणः जन्मः इति कृत्वा ब्रह्मजन्म अथवा ब्रह्मयोनि इति उच्यते। ब्रह्मयोनिना त्वया गुरुणा, by you who is a son of Brahman, त्वया एवं सर्वप्रकारेण मानुष्य आपत्तेः विचारं भवान् करोति, दैवी आपत्तेः विचारं भवान् एव करोति, सर्वं चिन्तनं भवान् एव करोति। एवं चिन्त्यमानस्य निरापदः मे संपदः, my sampatti is which kind of sampatti? Nirapadah, yatra apat eva nasti, sankatam eva nasti, that kind of sampat, prosperity. Katham sanubandhaha nasyuhu. Sanubandhana means that which continues. That sampatti is not
अविच्छिन्न यत्र छिन्नता नास्ति तादृशी वर्तते। तादृशी कथम न स्युः, सानुबंधा कथम न स्युः। मतलब मेरी जो संपत्ति है वो कैसी है, निरापद है। मतलब जहाँ आपत्ति ही नहीं है, जहाँ आपत्ति ही नहीं है और जिनका चिंतन बार बार आपके द्वारा किया जा रहा है, ऐसी संपत्ति कंटिन्यू क्यों न हो, अर्थात कंटिन्यू ही होगी, अनइंटरप्टेड। ओके, अर्थात it will be always uninterrupted because you are taking care of that. That is the meaning. ब्रह्मा योनिः कारणं यस्य तेन, योनि इत्यस्य कारणम् इत्यर्थः। ब्रह्मा एव कारणं यस्य तेन ब्रह्मयोनिना भवता, नाम किं, ब्रह्मपुत्रेण इति अर्थविशेषः। गुरुणा त्वया एव, गुरु इति शब्दस्य किमपि एवं न किं अस्माभिः कर्तुं शक्यते, राजपुरोहितेन, राजपुरोहितेन, त्वया नाम भवता, एवं एवं नाम उक्तप्रकारेण, यथा पूर्वम् उक्तं, चिन्त्यमानस्य नाम अनुध्यायमानस्य, यू आर थिंकिंग अबाउट माय वेलनेस। अतः एव निरापदाः, निरापदाः व्यसनहीनस्य, व्यसन इत्यस्य अर्थः संकटम् इति भवति, आपत् इति भवति। सो आपदरहितः मे संपत्, संपत् इत्यस्य बहुवचनम् अस्ति संपदः, मम संपत्तिः अथवा संपत्तयः सानुबन्धाः, सानुबन्धाः सानुस्युताः, अनुस्युत नाम यत् कंटिन्यू भवति, यस्मिन् छेदः न भवति, स्यूत किं न भवति, विच्छेदः न भवति, तादृशी संपत्ति कथं न स्युः, व्हाई इट शुड नॉट हैपन। अविच्छिन्नाः इति शब्दः प्रतिपाद्यते। सानुबन्धाः अविच्छिन्नाः कथं न स्युः, मे संपत् अविच्छिन्नाः कथं न स्युः, नाम स्युः एव, भवेदेव इत्यर्थः, भवेयुः एव। स्पष्टं, किमपि प्रष्टव्यं नास्ति चेत् विसरामि। Is the Brahma son of Brahman or Brahma? न ब्रह्मदेव, मानसपुत्र तु ब्रह्मदेवस्य साक्षात्। Are they called Vaivasvat? Are they called Vaivasvat? No, Vaivasvata means son of Vivaswan. It becomes Manu. So who is Vivaswan? Because there is so many places. Vivaswan, Period that- Vivaswan means it is a name of son. Vivaswan means son. Son in the sense S-U-N, the sun, one who shines. Surya Narayana. Tasya param. Surya Narayana. Surya Narayana. Yeah. Yeah, I got it. Surya Narayana. Surya's putra is Vaivasvata. विवस्वान् मनवे प्राह इति अस्ति खलु गीतायां। विवस्वान् इत्यस्य सूर्यः, वैवस्वत इत्यस्य अर्थः भवति सूर्यस्य पुत्रः, यमराजः। यम कठोपनिषदि आयाति खलु एषा कथा, वैवस्वताय मृत्यवे, मृत्युदेव। I was confused. Vaivasvan is the Surya Putra or Brahma Putra. That's why I want to clear it. जी, अस्तु। अधुना मुख्य कारणं किं, यदि सर्वं कुशलम् अस्ति, प्रजा साधु वर्तते, सम्पद्रहिता वर्तते चेत् भवन्तः आगमनकारणं किम्? अधुना अस्मिन् श्लोके दिलीपः स्वस्य हृदये यत् शल्यं वर्तते तत् शल्यं गुरोः पुरतः प्रतिपादयति। कथं? किन्तु वध्वां, किन्तु अयं शब्दः आगतः, किन्तु वध्वां तवैतस्यां, किन्तु वध्वां तवैतस्याम् अदृष्टसदृशप्रजं न मामवति सद्वीपा रत्नसूरपि मेदिनी। साधु श्लोकः, बहु साधु श्लोकः वर्तते, सुन्दरः। उच्यते एतत् सर्वं समीचीनं भोः, किन्तु बट् तव एतस्यां वध्वां पश्यतु कथं वदति सः। सः एवं न वदति मम पत्नी अस्ति खलु, मम पत्न्यां पुत्रः न जायते इति न वदति।
तव एतस्याम, she belongs to you, she is your putra vadhu, she is your what, sister, daughter in law, that way he says. तव एतस्याम वध्वाम अदृष्ट सदृश प्रजम माम सद्वीपा रत्नसूः अपि मेदिनी न अवति न प्रीणाति. What is the shalya? Your daughter-in-law, I am not having son from your daughter-in-law, and because of that, even though Prithvi, he has two wives, right? Means beloved wives. One who is Sudakshina, one is Sudakshina, another is Sakshat Bhuhu Nama Earth. So another wife is giving me lot of Ratna etc. Dhanadanyadikena samam samruddhim prapayati kintu tava etasyam vadvam adrishta sadrusham prajam. Adrishta nama na drishtah etavata kim sadrisha prajam mama yatha swarupam vartate mama यथा स्वभावः तादृशः पुत्रः मया न लभ्यते इति कृत्वा मम मनसि किमपि शल्यं वर्तते. यद्यपि तत्र मेदिनी, कीदृशी मेदिनी? रत्नसूः, या साक्षात् रत्नम् उत्पादयति सा भूमिः. इतोपि कीदृशी? सद्वीपाः. द्वीप इत्यस्य अर्थः ज्ञायते एव. सद्वीपाः रत्नसूः मां न अवति. She doesn't please me, even though she is giving lot of money etc. Money, ratna etc. Like that is the meaning. Is that clear? Even the of earth. ओके. आइलैंड बोलते यहाँ यस साइलेंट होता है ना, आइलैंड्स. सद्वीपाः मीन्स आइलैंड्स. ओके. अधुना अग्रिमं मल्लिनाथेन किम् उक्तं? किन्तु तव एतस्यां, तवैतस्याम् इति अस्ति खलु. तव एतस्यां वध्वां, वध्वां नाम किं? स्नुषायां. सो वधू इति शब्दः अस्ति दीर्घ उकारान्त, तथैव स्नुषा इति शब्दः सप्तमी विभक्ति क्रियते चेत् वध्वां स्नुषायां, स्नुषा मध्ये, पुत्रवधू मध्ये. वधूः जाया स्नुषा चैव इति अमरः. अमरकोशात् तत्र शब्दाः दीयन्ते. वधूः, वधूः जाया, जाया स्नुषा इति अर्थः. अदृष्ट सदृश्यानुरूपः प्रजाः येन तं. नाउ दिस इज द एडजेक्टिव ऑफ दिलीप. दिलीपः कीदृशः वर्तते? सः अदृष्ट सदृश प्रजः वर्तते. येन एतावता स्वसदृशं पुत्रं न दृष्टम् एतावता इति कृत्वा अदृष्ट सदृश प्रजं. मां सद्वीपा अपि, सद्वीपा द्वीपसहिता या वर्तते भूमिः, रत्नानि सूयते इति रत्नसूः. यद्यपि सा रत्नानि सूयते, तया रत्नानि सूयन्ते, तथापि मेदिनी न अवति न प्रीणाति इत्यर्थः. अवति इति धातोः प्रीणाति अर्थः कथम् उच्यते तस्य कृते अधुना व्याकरणस्य विशेषः. अवधातु रक्ष, रक्षण इति तस्य एकः अर्थः. गति इति द्वितीयः अर्थः. प्रीति आदि अर्थेषु उपदेशात् अत्र प्रीणने, अत्र तु प्रीणने अर्थे अयं स्वीकृतः. न प्रीणाति इति अर्थः. रत्नसूः अपि अनेन सर्वरत्नेभ्यः पुत्ररत्नम् एव श्लाघ्यम्. So see, if you don't have son and you might have lot of wealth, lot of money, still you have great sadness. Why? पुत्र रत्नम एव श्लाघ्यम अस्ति. जिनके घर पुत्र नहीं है
उनका घर उनको ही पता होता है कैसा होता है कि नहीं? तो आपको तो बताने की जरूरत नहीं, आप सारे पुत्रवन्तः सन्ति इति कृत्वा अग्रे सरामः। नूनम मत, हाँ ये कारण नहीं है, ये तो एक हो गया, लेकिन ठीक है नहीं ये पुत्र तो क्या बोलते ना, मैं तो दुखी हूँ ही, लेकिन पुत्र न होने के कारण मेरे जो पितर स्वर्ग में रहते हैं ना, स्वर्ग में हो चाहे पितृलोक में हो, है ना, वो अच्छे से पिंड ग्रहण नहीं कर पाते। वो ये चिंता करते रहते कि यदि दिलीप को पुत्र नहीं होगा तो हमें पिंडदान कौन करेगा, पिंडदान नहीं करेंगे आगे तो हम क्या खाएंगे, ऐसी चिंता उनको है। इसलिए वो पेट भर करके जब पिंडदान करते हैं ना, वो पेट भर के, जैसे हम आकंठ भोजन करते हैं ना, वो वैसे करते नहीं। वो क्या करते हैं, बचा करके रखते हैं, मतलब भूखे रहते हैं, खाते नहीं। क्यों? आगे जाकर के हमें पिंडदान देने वाला कोई नहीं होगा, श्राद्ध आदि करने वाला कोई नहीं होगा यदि दिलीप को पुत्र नहीं होगा। तो उस पितृलोक में रहने वाले पितृओं के मन में चलने वाला विचार, उसका विचार करके अभी दिलीप राजा बोलते हैं कि मुझे पुत्र प्राप्ति होनी चाहिए, नहीं है। तो अभी पितृओं का शोक मन में रखते हुए बोलते हैं, नूनम मत्तः परम वंशाः पिंड विच्छेद दर्शिनः न प्रकाम भुज श्राद्धे स्वदा संग्रह तत्पराः। शीघ्रं शीघ्रं अग्रेसरामः। मत्तः परम, आफ्टर मी, पिंड विच्छेद दर्शिन, they are able to see what? पिंड विच्छेद means they are not going to get pind, they are able to see that future. Then स्वदा संग्रह तत्पराः, they are tatpar in what? Swadha sangrah, whatever is offered in fire, that is called either swadha or swaha. Swaha is for devata and swada is for pitruds. So swada sangraha tatparaha, one who take a part of swada. So pinda grahana tatparaha, swada grahana tatparaha. Shraddhe, in shraddha kal, नूनम, इंडीड प्रकाम भूजः न भवन्ति। प्रकाम भूजः, यावत् इच्छा अस्ति, यावती इच्छा तावत् भोजनं, नाम किं, यथेष्ट भोजनं ते न कुर्वन्ति इति अर्थः। प्रकाम भूजः न भवन्ति, प्रकाम भूज मतलब जब तक शांति नहीं होती ना तब तक खाते रहना। जब तक इच्छा है कि ओ अभी मेरा पेट भर गया तब मैं शांत होऊंगा, तब मैं अभी बताऊंगा कि अरे नहीं चाहिए मुझे, लेकिन वो वैसे नहीं करते, वो भूखे रह जाते हैं। ओके, सो दैट इज द मीनिंग। मत्तः परम नाम किम, आफ्टर मी, आफ्टर मी हियर, मद अनंतरम, मेरे बाद, मेरे मरने के बाद, ऐसा अर्थ एक्चुअली है ना। मतलब यदि मैं दिवंगत हुआ तो मेरे बाद वहां पिंडदान देने वाला कोई नहीं है, ऐसा अर्थ। पिंड विच्छेद दर्शिनः, पिंडदानस्य विच्छेदम उत्प्रेक्षमाणाः के वंशाः, वंशाः नाम वंशोद्भवाः, पितरः, पितरः, they are able to see what, that there is going to be पिंड विच्छेद। स्वदा इति अव्ययम पितृभोज्य वर्तते, यदा आहुति प्रदीयते, यदि पितॄणां कृते वर्तते तदा स्वदा इति अव्ययं वर्तते इति अर्थः। एवं अभूत् तस्याः संग्रहे तत्पराः, यत् अग्निमध्ये स्थाप्यते स्वदा, तत् स्वदा ग्रहण तत्पराः आसक्ताः के पितरः। नाउ पिंड विच्छेद दर्शिनः एंड स्वदा संग्रह तत्परा आर एडजेक्टिव्स ऑफ पितर। ओके, श्राद्धे नाम किम, पितृकर्मणि, पितृदानं निवापः स्यात् श्राद्धं तत् कर्म श्राद्धतः। व्याख्या दीयते, श्राद्धं नाम किं, पितृकर्म इति अमरः। प्रकामभुजः इत्यस्य अर्थः द्रष्टव्यः, साधु वर्तते। पर्याप्त भोजिनः, पर्याप्त भोजिनः, जो जितना पर्याप्त है उतना खाने वाले, ते किं न भवन्ति, पर्याप्त भोजिनः न भवन्ति, प्रकाम भूजः न भवन्ति। सत्यम, indeed they don't get a kim shanti,
जब तक शांति नहीं हो जाती तब तक वो ऐसा नहीं। किं करेंगे? प्रकाम भुजः नाम ते पर्याप्त भोजनं न प्राप्नुवन्ति इत्यर्थः। किमर्थं न प्राप्नुवन्ति? यतो हि दे आर जस्ट कलेक्टिंग दैट स्वाहा स्वधा एक्सेट्रा। कामं प्रकामं पर्याप्तं, पर्याप्तम् इति अर्थः कथम् उच्यते? काम प्रकाम पर्याप्त इति शब्दः समानार्थिनः भवन्ति। एते शब्दाः समानार्थिनः, तस्मादेव प्रकाम, काम इत्यस्य अर्थः कृतः पर्याप्त भुजः। निर्धना हि आपद्धनं कियदपि संगृह्यन्ति इति भावः। निर्धनाः ये भवन्ति खलु, ते किं कुर्वन्ति? अग्रिमे काले तत्र आपत् आगमिष्यति, धनाभावः भविष्यति इति कृत्वा ते धनं संगृह्यन्ति, स्पेण्ड् न कुर्वन्ति। तादृशाः एते पितरः, ते अपि किं कुर्वन्ति? संग्रहं कृत्वा स्थापयिष्यन्ति। कस्मात्? ते जानन्ति अग्रे गत्वा पुत्रः नास्ति इति कृत्वा श्राद्धादिकर्म न भविष्यति। अस्तु, अग्रिमं श्लोकं प्रति गच्छामि। इतोपि एकम् उच्यते, साधु वर्तते। मत्परं दुर्लभं मत्वा नूनम् आवर्जितं मया, पयः पूर्वैः स्वनिश्वासैः कवोष्णमुपभुज्यते। ये कवोष्णम जलम उपभुज्यते, वॉट एवर दे ड्रिंक। नाउ प्रीवियस श्लोक रिगार्डिंग पिंड भोजनम, अस्मिन् श्लोके पानं, ते पानमपि कथं कुर्वन्ति? शीतजलं जलपानं ते न कुर्वन्ति, कवोष्णम् उपभुज्यते। कस्मात् कवोष्णं भवति? उष्णताम् अथवा औष्ण्यं कर्तुं तत्र किम् अस्ति? तेषां निश्वासाः, तेषां निश्वासैः कवोष्णं जलम् उपभुज्यते। पश्यन्तु कथमस्ति। मत्परम दुर्लभम बत्वा, आफ्टर मी, देर आफ्टर, आफ्टर मेरे बाद, दुर्लभम मत्वा, now even I am not going to get, we are not going to get water, drop of water, whatever. Maya avarjitam, offered by me. So now whatever I am offering, they take that drink, they take that water, but that how they drink? Payaha nama water. Purvaihi nishvasaihi kavoshnam. Because of their uchchavasa, they are now thinking a lot. And therefore, ओ कैसा होगा हमारा, ऐसे चिंता करते करके वो पानी पीते हैं, तो उनके उष्ण श्वास पानी को जाकर के मिलते हैं, और उनके उष्ण श्वास के कारण जल कैसा होता है? कवोष्णम, कवोष्णम लिटल वार्म, उपभुज्यते नूनम। सो दैट इज द शल्य, अनदर शल्य। तो मेरे पितर, मेरे कारण, मुझे पुत्र नहीं, इसके कारण वो ना पानी पी पाते हैं अच्छे से, ना पूरा आपेट भोजन कर पाते हैं। तो इस शल्य को बता रहे हैं राजा दिलीप। मल्लिनाथ, मत्परम मद अनंतरम दुर्लभम मत्वा न दुर्लभ्यम मत्वा मया आवर्जितम दत्तम, आवर्जितम नाम दत्तम, पयः, पयः नाम जलम, पूर्वैः पितृभिः, पूर्वै अत्र पूर्व इत्यस्य अर्थः पितृभिः, स्वनिश्वासैः, स्वनिश्वास कदा आयाति? यदा दुःख भवति तदा दुःखे जायते इति दुःखजैः निश्वासैः। कवोष्णम, कवोष्णम ईषत् किंचित् उष्णम, यथा तथा उपभुज्यते नूनम इति तर्के। कवोष्णम इति कु शब्दस्य कवादेशः तत्र भवति। कु इति शब्द वस्तुतः, ततः कव अव आदेशः भविष्यति। कव प्लस उष्णम कवोष्णम इति रूपं भवति। कोष्णम, कवोष्णम, मंदोष्णम, कदुष्णम,